विषेय शल्यानामुखा शिवो नः सुमना भव। चन्दनोपपर्दिनो विशल्यो बाणभागुं आनेषण्णस्यैषव बृहस्य निषङ्गतिः जाते हेते मे दुष्टमहस्ते बभूवते तनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधाय नातताय विष्णवे उभाभ्यामुदते नमो बाहुभ्यातवदम्बने पारितेदं वनो हेति अस्मान् विनतु विश्वतः अतो यायुषुदिस्तमारे अस्मान्निदेहितम्। नमस्ते अस्तु भगवान् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिभुवान्तकाय त्रिकानिकालाय कलानिरुद्राय नीलकण्ठाय मुजुञ्जयाय सवेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। शय्यानामुखा शिवो नः सुमना भव। चन्दनोपपर्दिनो विशल्यो बाणभागुं आनेषण्णस्यैषव बृहस्य निषङ्गतिः जाते हेते मे दुष्टमहस्ते बभूवते तनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधाय नातताय विष्णवे उभाभ्यामुदते नमो बाहुभ्यातवदम्बने पारितेदं वनो हेति अस्मान् विनतु विश्वतः अतो यायुषुदिस्तमारे अस्मान्निदेहितम्। नमस्ते अस्तु भगवान् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिभुवान्तकाय त्रिकानिकालाय कलानिरुद्राय नीलकण्ठाय मुजुञ्जयाय सवेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। शय्यानामुखा शिवो नः सुमना भव। चन्दनोपपर्दिनो विशल्यो बाणभागुं आनेषण्णस्यैषव बृहस्य निषङ्गतिः जाते हेते मे दुष्टमहस्ते बभूवते तनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधाय नातताय विष्णवे उभाभ्यामुदते नमो बाहुभ्यातवदम्बने पारितेदं वनो हेति अस्मान् विनतु विश्वतः अतो यायुषुदिस्तमारे अस्मान्निदेहितम्। नमस्ते अस्तु भगवान् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिभुवान्तकाय त्रिकानिकालाय कलानिरुद्राय नीलकण्ठाय मुजुञ्जयाय सवेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः।